ॐ श्री गुरुभ्यो नमः। हरिः ॐ। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुं गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्री पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम्। कुम्भोद्धूत्रिः सम्भृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्स्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्भोधेर्मध्यभाजि त्रिकूटे क्रीडञ्छैले यूथपोऽयं वशाभिः सर्वान् जन्तून् अत्यवर्तिष्ठ शक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदानप्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैः सार्धं त्वत्प्रनुन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकामान् त्वत्सेवाया वैभवाद्दर्निरोधं युध्यन्तं तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः आर्तिव्यक्तप्राक्तन् ज्ञानप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्यन्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादित्परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यं व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे स हस्ती त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वत्तन्त्वाञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं धिष्णै विष्णो पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम्
दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्ववदितरदेवतांशजानां शापेन प्रथितजरेऽथ निर्जरेन्द्रे देवेष्वप्यपसुरजितेषु निष्प्रभेषु सर्वाद्याः कमलजयमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरन्तदानीं प्रादुष्यन्नवरद पुरुः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानं कृतवति दानवैः मन्थानन्नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमि वोद्वहन् खगेन्द्रे सद्यस्त्वं विनिविहतवान् पयः पयोधौ आधाय धृतिमथ वासुकिं वरत्रां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोत्सुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषिः कमठतनुं कठोरपृष्ठाम् वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्ष्ययोजनेन अम्बोदेः कुहरगतेन वश्मणा त्वं निर्मग्नं क्षितिधरणार्थमुन्निथिनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्दामभ्रमणजवोन्नमद्गिरीन्द्रन्यस्तैकत्स्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्तानुनुवुरुपात्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमि नक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वङ्करयुग कृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतारवर्णनं सप्तविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टाविंशतितमं दशकम् अमृतमथने कालकूटाद्युत्पत्तिवर्णनं लक्ष्मीस्वयंवरं वर्णनम् अमृतोत्पत्तिवर्णनं च गरलन्तरलानलं पुरस्तात् जलधेरुद्विजगाल कालकूटम् अमरस्तुतिवादमोदनिघ्नः पपौ भवत्प्रियार्थं विमथस्तु सुरासुरेषु जाता सुरभिस्तामृषिषु न्यधास्तिधामन् हयरत्नमद्भूदथे भद्रत्नं द्युतरुच्चाश् द्युतरुरुश्चाप्यसरःसुरेषु तानि जगदीश भवत्परा तदानीं
कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः सकलोऽपि स्पृहयां बुभूव लोकः त्वयि दत्तहृदये तदैव देव्यै त्रिदशेन्द्रौ मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहारप्रमुखैस्ताममरादयोन्वभूषन् वर्णस्त्रजमात्तभृङ्गनादां दधती सा कुचकुम्भमन्दयाना पदशिञ्चित मञ्चुनूपुरा त्वां कलितव्रील विलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्ययनवयापि दिव्यमाला उरसा तरसा ममानिथैनाम् उरसा तरसा ममानिथैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसद्दीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः दास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थतोऽम्बुरे राशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कलाकूटाद्युत्पत्तिवर्णनं लक्ष्मीस्वयंवर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकोनत्रिंशत्तमं दशकं देवानाममृतोत्पलब्धिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधित भवत्प्रभावात् उद्यस्व यूथकलहादितिजा बभूवुः श्यामां वचसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमङ्गलमण्डलभुङ्गरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुत्सवदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामित्यारूढरागविवशानभियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधाकलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणां पङ्क्तिं प्रभेदविनिवेशितदेवदैत्याः लीलाविलासगतिभिः समदाः सुधां ताम् अस्मास्वियं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्धपरिपीतसुधं व्यलावीः त्वत्तः सुधाहरणयोग्यफलं परेषु
दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेत्थमूर्च्छति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमथ मालिमुखाञ्जघन्तः त्वं कालनेमिमथ मालिमुखाञ्जघन्थ शक्रो जघानबलिजम्भवलान् सपाकान् शुष्कार्द्र दुष्करवधे निमुचौ च लूने फेनेन नारदगिरा न्यरुणो रणन्त्वम् योषावपुर्दनुजमोहनमाहितन्ते श्रुत्वा विलोकन् कुतूहलवान् महेशः भूतैः समङ्गिरिर्जया च गतः पदन्ते स्तुत्वा ब्रवीदभिमतन्त्वमथोतिरोधाः आरामसीमनि च कन्दुकद्घातलीलालोलायमाननयनाङ्कमणिं मनोज्ञां त्वामेष वीक्ष्य विगलद्वसनां मनो भूवेगादनङ्गरिपुरङ्ग समालिलिङ्ग भूयोऽपि भूयोऽपि वदृत्तवतीमुपध्याव्य देवः वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववातनिकेतनाथ इति श्रीमन्नारायणीये देवानाममृतोत्पलब्धिप्रकरणवर्णनम् नाम एकोनत्रिंशततमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रिंशत्तमं दशकं वामनावतारवर्णनम् शक्रेण संयति हतोऽपि बलर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमानभयनिलीनसुरान्त्रिलोकी चक्रे वशे स तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशाददितिर्विषण्णा तं काश्यपन्निजपतिं शरणं प्रपन्ना त्वत्पूजनन्तदुदितं हि पयोव्रताख्यं साद्वादशहं साद्वादशामह साद्वादशाहम् अचरत् वै भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्च तामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि मदितेः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं साद्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरगणे कृततूर्यघोषे बद्धाञ्जलिं जय जयेति नतुः पितृभ्यां त्वन्त्वक्षणे पटुतमौ वटुरूपमाधाः तावत् प्रजापतिमुखैर्रूपनीयमौञ्जीदण्डाजिनाक्षवलयादिभिरर्चमानः देदीप्यमानवपुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भाविमहिमोचितगौरवं प्राक् व्यावृण्वतेव धरणीं चलयन्न यासीः
छत्रं परोष्मतिरणार्थमिवादधानः दण्डं च दानवजनेष्विव सन्निधातुम् तान्नर्मदोत्तरतटे हयमेधशालाम् आसेदुषित्वैरुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनु सनत्कुमारः योगी नु कोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमयसुः सुरः त्वां रूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिनिञ्ज्य पादौ तत्तोयमन्वधृतमूर्धनितार्थ तत्तोयमन्वधृतमूर्धनि तीर्थतीर्थं प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनु तदिनन्दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्वं विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम त्रिंशततमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकत्रिंशत्तमं दशकं हरणवर्णनम् प्रीत्या दैत्यस्तव तनुं महःप्रेक्षणाः सर्वथापि प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन्न जितरचयन्नञ्जलिं सञ्जगाद मत्तः किन्ते समभिलषितं विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरम उपाकर्ण्य कारुण्यपूर्णोऽप्यास्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथस्त्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मान्त्रिपदमिह कियाचसे बालिशत्स्त्वं सर्वां भूमिं वृणु किममुनेत्या लपत्वान् स धृप्यन् यस्माद्दर्पात्रिपदपरिपूर्य तक्षमः क्षेपवादान् बन्धं चासावगम दतदर्होऽपि गाढोपशान्त्यै पादत्रया यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु काममेत्थतोऽयं दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तं मामादेयं हरिरयमितव्यक्तमेवावभाषे याचस्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि सप्राप्य यत्तोयपूर्वम् निस्सन्देहं दितिकुलपतौ त्वयैशेषर्पणं तत् व्यातन्वाने मुमुचुरुषयः सामराः पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाङ्घ्रन्निजपदगतं पुण्डरीकोद्भवोत्सौ कुण्डीतोयैर्रसि च
रसिचद् अपुनाद्य जलं विश्वलोकान् तोयैरसिचद् अपुनाद्य जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुननुते खेचरैरुत्सवेऽस्मिन् भेरीन् निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यात् स्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोत्ते देवो देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तात्तीर्यीकन्दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्त्ववित्वाम् दर्पोच्छित्यै विहितमखिलं दैत्यसिद्ध्योऽसि पुण्यै लोकस्तेस्तु त्रिदिव विजयी वासवत्सञ्च पश्चात् मत्सान्युज्यं भज मत्स्यां पूज्यं भज च पुनरिञ्च अन्वगृह्णाबलिन्तं विप्रैः सन्तानितमखमहरः पाहि वातालयेश इति श्रीमन्नारायणीये वर्णनं नाम एकत्रिंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वात्रिंशततमं दशकं मत्स्यावतारवर्णनं पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यथाः कश्चन बालमीनः सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यथाः कश्चन बालमीनः क्षिप्तञ्जले त्वाञ्चकितं व्यलोक्य निन्येऽम्बुपात्रेण मुनिस्वगेहं स्वल्पैरभोभिः कलशीञ्च कूपं वापीं सरश्चानशिष्ये विभो त्वं योगप्रभावाद्भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्त्वेति वदनन्ययासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धम् अपार वाणिर्युद्घूर्णमानः शरणय्ययौ त्वां धरान् त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् जशाकृतं योजनलक्ष्यदीर्घां दधानमुच्चैस्तरतेजसन्त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः
आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनिपुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तं वैश्वस्वताख्यं मनुमादधानः क्रोधदः हयग्रीव अभिधृतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैतन्निगमन् गृहीत्वा विरिञ्च ये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।